भविष्यत्कालार्थकरूपाणि दृष्टवन्तः। अद्यतनसंस्कृतसम्भाषणाभ्यासवर्गे भूतकालार्थकक्रियापदानि पश्यामः। पुनश्च तेषां क्रियापदानां वाक्यरचनाभ्यासमपि कुर्मः। अतः सिद्धाः भवन्तु। अद्य वयं भूतकालार्थकक्रियापदानि उपयुज्य वाक्यं कर्तुं प्रयत्नं करवाम। भूतकालार्थे क्रियाः कथं भवन्ति इति पश्यन्तु। पठति, बालकः पठति, वयं जानीमः वर्तमानकालार्थकक्रियापदमस्ति। बालकः अपठत्, बालकः अपठत्, कार्यम् अभवत्। जनः चलति, जनः चलति, जनः अग्रे चलिष्यति। जनः अचलत्, जनः अचलत्, कार्यं समाप्तं। बालिका खादति, बालिका खादति, बालिका अखादत्, अखादत्। बालः धावति, बालः धावति, बालः तत्समये अधावत्, ह्यः अधावत्। क्रीडापटुः क्रीडति, क्रीडति, अक्रीडत्, अक्रीडत्, कार्यं समाप्तम्। अपठत्, अचलत्, अखादत्, अधावत्, अक्रीडत्। पुरुषः गच्छति, पुरुषः गच्छति, पुरुषः इदानीं गच्छति, अनन्तरं गमिष्यति, किन्तु तस्मिन् समये अगच्छत्, कार्यं समाप्तम्। अगच्छत्। आगच्छति, बालकः आगच्छति, बालकः आगच्छत्। बालिका गायति, गायति, अगायत्, अगायत्। पिबति, पिबति, अपिबत्, अपिबत्। लिखति, लिखति, भूतकालार्थे अलिखत्, अलिखत्। एवम् अत्र भूतकालार्थकक्रियारूपाणि सन्ति। पश्यन्तु। अपठत्, अचलत्, अखादत्, अधावत्, अक्रीडत्, अगच्छत्, आगच्छत्, अगायत्, अपिबत्, अलिखत्। एवं सर्वत्र अ इति प्रथमाक्षरं दृश्यते। आगच्छति इत्यत्र आ इति अक्षरं यद्यपि अस्ति, सन्धिकारणात् आगच्छत् इत्येव भवति। उपसर्गः प्रप्रथमं भवति, अनन्तरम् अ इति योजयित्वा सन्धिं कृत्वा वयं क्रियारूपं वदामः। अग्रे पश्यन्तु पुनः। ताडयति, अताडयत्, ताडयति, अताडयत्। हसति, अहसत्, हसति, अहसत्। तरति, अतरत्, तरति, अतरत्। क्रन्दति, अक्रन्दत्, क्रन्दति, अक्रन्दत्। समूह उद्धरेदात्मानात्मानाम में यह कहते हैं। पोडुरी बुजी ज्वाइन टू द ग्रुप उद्धरेदात्मानात्मानाम वायर इनवाइट लिंक। क्षिपति, अक्षिपत्, क्षिपति, अक्षिपत्। पचति, अपचत्, पचति, अम्बा पचति, अम्बा अपचत्। नृत्यति, अनृत्यत्, नृत्यति, अनृत्यत्। एवम् अत्र लट्लकाररूपाणि अपि सन्ति, वर्तमानकालार्थकरूपाणि अपि सन्ति, भूतकालार्थक लङ्लकाररूपाणि अपि अत्र सन्ति। పశ్యంతు. మీరు కూడా దీనికోసం ప్రయత్నిస్తూ ఉన్నారా?
ఎవరి ముందైనా ఇంగ్లీష్లో తడబడకుండా కాన్ఫిడెంట్గా ఫ్లూయెంట్గా మాట్లాడాలి అని ప్రయత్నిస్తూనే ఉన్నారా? ఎంత ప్రయత్నించినా కూడా వాక్యం రచయామ. గచ్చతి అగచ్చత్. బాలకः గచ్చతి, బాలకः అగచ్చత్. బాలికా గచ్చతి, బాలికా అగచ్చత్. వాహనం యానం గచ్చతి, యానం అగచ్చత్. వాహనం అగచ్చత్. బాలకः ఆగచ్చతి, బాలకः ఆగచ్చత్. బాలికా ఆగచ్చతి, బాలికా ఆగచ్చత్. వాహనం ఆగచ్చతి, వాహనం ఆగచ్చత్. एवं वाक्यानि रचयितुं भवन्तः प्रयत्नं कुर्वन्तु. इदानीं वचनानि वयं पश्यामः. भूतकालार्थक बालिका अगच्छत्, एका एव अस्ति, अगच्छत्. जनद्वयमस्ति, अगच्छताम्, अगच्छतां. जनाः बहुवचने गच्छन्ति, जनाः अगच्छन्, जनाः अगच्छन्. एकवचने अगच्छत्, द्विवचने अगच्छतां, बहुवचने अगच्छन्. आगच्छत्, आगच्छताम्, आगच्छन्. अगच्छत्, अगच्छताम्, अगच्छन्. आगच्छत्, आगच्छताम्, आगच्छन्. एवम् एकवचने, द्विवचने, बहुवचने रूपाणि सम्भवन्ति. अपठत्, पठति, अपठत्. पठतः, अपठताम्, अपठताम्. पठन्ति, छात्राः पठन्ति, छात्राः अपठन्, अपठन्. लिखति, अलिखत्. द्वौ लिखतः, अलिखताम्, अलिखताम्. बहवः लिखन्ति, अलिखन्, बहवः अलिखन्. अपठत्, अपठताम्, अपठन्. अलिखत्, अलिखताम्, अलिखन्. एकवचने, द्विवचने, बहुवचने च. इदानीं वाक्यानि रचयितुमपि प्रयत्नं कुर्मः. भूतकालार्थकवाक्यानि कथं सम्भवन्ति इति अत्र सावधानं पश्यन्तु. सः अपठत्, सः पठति, सः पठिष्यति, सः अपठत्. क्रमेण वर्तमानकालार्थकवाक्यं सः पठति, भविष्यत्कालार्थकवाक्यं सः पठिष्यति, भूतकालार्थकवाक्यं सः अपठत्, सः अपठत्. तौ अपठतां, तौ अपठतां. तौ पठतः, तौ पठिष्यतः, तौ अपठताम्. बहुवचने पश्यन्तु. ते अपठन्. वर्तमानकाले ते पठन्ति, भविष्यत्कालार्थे ते पठिष्यन्ति, भूतकालार्थे ते अपठन्. मध्यमपुरुषवाक्यं पश्यन्तु. त्वम् अपठः. वर्तमानकालार्थकवाक्यं कथं भवति? त्वं पठसि. भविष्यत्कालार्थकवाक्यं त्वं पठिष्यसि. भूतकालार्थकवाक्यं त्वम् अपठः. द्विवचने युवाम् अपठतां, युवां पठिष्यथः, युवां पठथः, युवां पठिष्यथः, युवाम् अपठतम्. क्रमेण वर्तमानकालार्थे, भविष्यत्कालार्थे, भूतकालार्थे च. बहुवचनं पश्यन्तु. यूयम् अपठत, यूयम् अपठत. वर्तमानकालार्थे यूयं पठथ, भविष्यत्कालार्थे यूयं पठिष्यथ, भूतकालार्थे यूयम् अपठत. पश्यन्तु. अत्र
त्वम् अपठः, युवाम् अपठतं, यूयम् अपठत इति मध्यमपुरुषवाक्यानि। उत्तमपुरुषवाक्यानि पश्यन्तु। अहम् अपठं भूतकालार्थकवाक्यम्, अहम् अपठं। वर्तमानकालार्थे कथं भवति? अहं पठामि, अहं पठिष्यामि इति। भविष्यत्कालार्थे अहम् अपठं, कार्यं समाप्तम्, अहम् अपठम् इति भूतकालार्थकवाक्यं। द्विवचने पश्यन्तु, आवाम् अपठाव। वर्तमानकालार्थे कथं भवति? आवां पठावः। भविष्यत्कालार्थे आवां पठिष्यावः। भूतकालार्थे आवाम् अपठाव। बहुवचनवाक्यं पश्यन्तु। उत्तमपुरुषे वयम् अपठाम, वयम् अपठाम। वर्तमानकालार्थे वयं पठामः। भविष्यत्कालार्थे वयं पठिष्यामः। भूतकालार्थे वयम् अपठाम। इतोपि कानिचन वाक्यानि पश्यन्तु। सा अपिबत्, ते अपिबताम्, ताः अपिबन्। क्रमेण एकवचने, द्विवचने, बहुवचने, प्रथमपुरुषे। मध्यमपुरुषे त्वम् अपिबः, युवाम् अपिबतं, यूयम् अपिबत। So, what's the plan for today? Poho sheath. अग्रे पश्यन्तु। मध्यमपुरुषे त्वम् अपिबः, युवाम् अपिबतं, यूयम् अपिबत, अहम् अपिबम्। उत्तमपुरुषे अहम् अपिबम् एकवचने, अहम् अपिबम् द्विवचने, आवाम् अपिबाव, बहुवचने वयम् अपिबाम। भवन्तः सदा स्मरन्तु, वर्तमानकालार्थे लट् लकारस्य उपयोगं वयं कुर्मः। यथा संस्कृते 10 लकाराः सन्ति। लट् लिट् लुट् लृट् लेट् लोट् लङ् लिङ् लुङ् लृङ् चेति। तेषु लट् लकारं वयं वर्तमानकालार्थे उपयोगं कुर्मः। अत्र लट् लकाररूपाणि सन्ति। वाक्यरचनार्थम् अभ्यासमपि कुर्वन्तु। कर्तृपदकोष्ठकं पश्यन्तु। सः भवति, तौ भवतः, ते भवन्ति, सा भवति, ते भवतः, ताः भवन्ति, तत् भवति, ते भवतः, तानि भवन्ति। मध्यमपुरुषे त्वं भवसि, युवां भवतः, यूयं भवथ। उत्तमपुरुषे अहं भवामि, आवां भवावः, वयं भवामः। एवं क्रमेण एव वाक्यरचनां भवन्तः कुर्वन्तु। कर्तृपदं क्रियापदं च संयोजितं च भवेत्। अद्यतन भविष्यति लृट् लकारः। सामान्य भविष्यत्कालार्थे सम्भाषणार्थं वयं लृट् लकाररूपाणाम् उपयोगं कुर्मः। अत्र कोष्ठकं पश्यन्तु। कर्तृपदकोष्ठकम् एवं भवति, तत्र परिवर्तनं नास्ति। किन्तु क्रियापदविभागे पश्यन्तु। भविष्यति, भविष्यतः, भविष्यन्ति, भविष्यसि, भविष्यथः, भविष्यथ, भविष्यामि, भविष्यावः, भविष्यामः। एवं कर्तृपदेन साकम् एतानि क्रियापदानि सम्यक् योजयित्वा वाक्यानि रचयन्तु। इदानीम् अत्र पश्यन्तु। अनद्यतनभूते लङ् लकारः भवति। अनद्यतनभूतकाले लङ् लकारः भवति। वयं सामान्यव्यवहारार्थं, सम्भाषणव्यवहारार्थं लङ् लकारस्य उपयोगं कुर्मः। भूतकालार्थकं द्योतयितुं, सूचयितुं च। लङ् लकाररूपाणि भवन्तः पश्यन्तु। अभवत्, अभवताम्, अभवन्। यदा वाक्यं रचयामः, सः अभवत्, तौ अभवतां, ते अभवन्। एवं संयोजयन्तु। सा अभवत्, ते अभवतां, ताः अभवन्। तत् अभवत्, ते अभवतां, तानि अभवन्। मध्यमपुरुषे
त्वम् अभवः, युवाम् अभवतं, यूयम् अभवत। उत्तमपुरुषे अहम् अभवम्, आवाम् अभवाव, वयम् अभवाम। एवं क्रमेण सम्यक् योजयित्वा एतादृशानि बहूनि वाक्यानि भवन्तः रचयितुं शक्नुवन्ति। लट्लकाररूपाणां, लृट्लकाररूपाणां, लङ्लकाररूपाणाम् अभ्यासं सम्यक् कुर्वन्तु, कण्ठपाठं कुर्वन्तु, पुनः पुनः वदन्तु, वाक्येषु प्रयोगं कुर्वन्तु, संस्कृतसम्भाषणम् आत्मविश्वासेन कुर्वन्तु।